ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरि ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता संधिः। सैषा गणेश विद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। सर्वत्राधीयानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयम्
यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यम यम काममधीते तम तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामसस्रञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धिर्जयति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत्। श्री गणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मण वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मंत्रानेव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। ओम अस्य श्री गणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता। ओम गं योगाय स्वाहा। ओम गं बीजं विद्याशक्ति गणपतिर्प्रीत्यर्थे जपे विनियोगः। छन्दर्ष्यादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या समायुक्तं विभूतिभिरुपासितं एवं ध्यात्वा गणेशानं मानसे पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21वारं तो जपं कुर्यात् प्रजापते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्निहत्य स्म करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे
स्मरणेन पुनर्ढुण्डे वीर्ययुक्तान् कुरुस्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धप्रदा मन्त्रा भवन्तो त्वत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बागेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तो मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमवाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रज्ञां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिमते लेभिरे च प्रजापते एलः कीलकमाद्यम वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं स ददर्शैव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दके विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मैलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभे ध्रुवम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वममाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम्
अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निच्रित गायत्री छन्दः गणपतिर्देवता। ओम गंगणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामसस्रञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धिर्जयति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। श्री गणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मंत्रानेव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। ओम अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता
ओम गं योगाय स्वाहा। ओम गं बीजं विद्या विद्याशक्ति गणपतिर्प्रीत्यर्थे जपे विनियोगः। छन्दर्ष्यादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्या विद्या समायुक्तं विभूतिभिरुपासितं एवं ध्यात्वा गणेशानं मानसे पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। एकविंशतिवारं तो जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान्निहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्ताः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते। वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धप्रदा मन्त्रा भवन्तो त्वत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बागेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तो मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमवाप्नोति। नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रज्ञां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिमते लेभिरे च प्रजापते। एलः कीलकमाद्यम वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं स ददर्शैव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः। गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दके विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा।
एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रितगायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं
यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यम यम काममधीते तम तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामसस्रञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। श्रीगणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मंत्रानेव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। ओम अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता। ओम गं योगाय स्वाहा। ओम गं बीजं विद्याशक्ति गणपतिर्प्रीत्यर्थे जपे विनियोगः। छन्दर्ष्यादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्यासमायुक्तं विभूतिभिरुपासितं एवं ध्यात्वा गणेशानं मानसे पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21वारं तो जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्निहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्ताः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे
स्मरणेन पुनर्ढुण्डे वीर्ययुक्तान् कुरुष्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धप्रदा मन्त्रा भवन्तो त्वत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बागेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तो मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमवाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रज्ञां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिमते लेभिरे च प्रजापते एलः कीलकमाद्यम वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं स ददर्शैव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मैलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वममाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरं
अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निच्रित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामसस्रञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् श्रीगणेशकीलकस्तोत्र दक्ष उवाच गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः मुदगल उवाच कीलकेन विहीनाश्च मन्त्रानेव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद ओम अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता
ओम गं योगाय स्वाहा। ओम गं बीजं विद्याशक्ति गणपतिर्प्रीत्यर्थे जपे विनियोगः। छन्दर्ष्यादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्येव दक्ष षडङ्गानाचरेत् सुधीः। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते। विद्यासमायुक्तं विभूतिभिरुपासितम् एवं ध्यात्वा गणेशानं मानसे पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत्। 21वारं तो जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपः कृताः तदा त्वं तान्निहत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेशते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्ढुण्ढे वीर्ययुक्तान् कुरुस्वते। सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते। वक्रतुण्डाय ते नमः। उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धप्रदा मन्त्रा भवन्तो त्वत्प्रसादतः। गणेशाय नमस्तुभ्यं हेरम्बागेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तो मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमवाप्नोति। नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रज्ञां सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिमते लेभिरे च प्रजापते। एलः कीलकमाद्यम वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं स ददर्शैव तन्मे वद कुतूहलं। पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यश्च कथं सोऽपि पापि दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः। गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दके विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा।
एतत्ते कथितं सर्वं मेलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं
यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यम यम काममधीते तम तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामसस्रञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धिर्जयति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राह्यत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत्। श्रीगणेशकीलकस्तोत्र। दक्ष उवाच गणेशकीलकं ब्रह्मण वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धिदं पूर्णभावतः। मुदगल उवाच कीलकेन विहीनाश्च मंत्रानेव सुखप्रदाः आदौ कीलकमेवं वै पठित्वा जपमाचरेत् तदा वीर्ययुता मंत्रा नानासिद्धिप्रदायकाः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चाङ्गिरसा मह्यं गुह्यतमं परं सिद्धिदं वै गणेशस्य कीलकं शृणु मानद। ओम अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता। ओम गं योगाय स्वाहा। ओम गं बीजं विद्याशक्ति गणपतिर्प्रीत्यर्थे जपे विनियोगः। छन्दर्ष्यादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष षडङ्गानाचरेत् सुधीः ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणी विहीनं च चतुर्भुज विराजितं शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्या समायुक्तं विभूतिभिरुपासितं एवं ध्यात्वा गणेशानं मानसे पूजयेत् पृथक् पंचोपचारकैर्दक्ष ततो जपं समाचरेत् 21 तो जपं कुर्यात् प्रजापते ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत् रूपं बलं श्रियं देहि यशो वीर्यं गजानन मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोस्तुते। यदा देवादयः सर्वे कुण्ठिता दैत्यपहकृताः तदा त्वं तान्निहत्य स्म करोषि वीर्यसंयुतान् तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुस्व त्वं नमो नमः। शक्तयः कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्तः सवीर्याश्च कृता विघ्नेश ते नमः। चराचरं जगत् सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं ढुण्ढे स्मरणेन कृतं च ते तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवैव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे
स्मरणेन पुनर्ढुण्डे वीर्ययुक्तान् कुरुष्वते सर्वं सत्ता समायुक्तं मन्त्रपूजादिकं प्रभो मम नाम्ना भवतु ते वक्रतुण्डाय ते नमः उत्कीलय महामन्त्रान् जपेन स्तोत्रपाठतः सर्वसिद्धप्रदा मन्त्रा भवन्तो त्वत्प्रसादतः गणेशाय नमस्तुभ्यं हेरम्बागेकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तो मन्त्राणाम् उत्कीलनकरं परं यः पठिष्यति भावेन जप्त्वा ते मन्त्रमुत्तमं स सर्वसिद्धिमवाप्नोति नानामन्त्रसमुद्भवाम् एनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर मन्त्रज्ञां सिद्धिमालभत् विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिमते लेभिरे च प्रजापते एलः कीलकमाद्यम वै कृत्वा मन्त्रपरायणः गतः स्वानन्दपूर्यां स भक्तराजो बभूवः शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्यतो गणेशदर्शनेनैव ज्योतिरूपो बभूवः दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं स ददर्शैव तन्मे वद कुतूहलं पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यश्च कथं सोऽपि पापि दर्शनयोग्यकान् मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दके विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा एतत्ते कथितं सर्वं मैलस्य चरितं शुभं यः शृणोति स वै मर्त्यः भुक्तिं मुक्तिं लभेत् ध्रुवम्।